सहस्राणि सहस्रदा बाहुस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्याः तेषां सहस्रयोजने वसन्वानि तन्मसि महत्यर्णवेन्तरिक्षे भवाधि नीलग्रीवाश्रुतिकण्ठा शरदाक्षमाचराः नीलग्रीवाश्रुतिकण्ठादिवगो रुद्रा उपस्मिताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो ऋषिकासक्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनाः ये तीर्थानि प्रचलन्ति शकावन्तो निशङ्गिनः एतावन्तश्च भूयाभूतश्च दिशो रुद्रावितस्थिरे एताभूतसहस्रयोजने वसन्वानि तन्मसि रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिवे सामन्नं वातो वर्षभ्यो दशप्राचीर्दशदक्षिणान्द्रप्रदेशीर्दशोदिशीर्दशोर्भासेभ्यो नमस्ते नो प्रलयन्दुलेयन्धिस्वायच्च भवद्वेष्टिदम् भोजम् भेद्रामि त्र्यम्बकयजामहे सुगन्धिम् पुष्टिवर्धनात् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्